नमस्कार मित्राणि। सिद्धान्तकौमुद्याः द्वादिप्रकरणपाठे सर्वेषां श्रोतॄणां स्वागतम् अस्ति। अद्य 20+ पाठो वर्तते। विगते पाठे अलधातोः रूपाणि उक्तानि। अतोल्रान्तस्य इति सूत्रं च प्रसंगात् व्याख्यातम्। ततः अग्रे अद्य पाठः प्रारभ्यते। अग्रे धातुरस्ति ञि फला विसरणे। अयं धातुः ञीत् वर्तते। धातोः आदिः ञि शब्दः इत्संज्ञकः आदिर्ञीटुडवः इति सूत्रेण तस्य लोपो भवति। अन्त्यश्च आकारः इत्संज्ञकः तस्यापि लोपो भवति। फल धातुर्भवति। अनुबन्धलोपे धातुरूपं फल इति दृश्यते। तत्र ञित्वस्य फलमस्ति। ञि शब्दस्य इत्संज्ञा करणस्य फलमस्ति ञीतः क्तः इति सूत्रेण वर्तमानेऽपि काले अक्तो प्रत्यय विधानम्। ञीतः धातोः वर्तमाने अक्तः भवति। आकारस्य इत्संज्ञायाः फलम् आदितश्च इति सूत्रेण निष्ठायाः ऋणनिषेधः। अतः तत्तत् फलसंग्रहाय धातोः अस्य ञीत्करणम् आदित्करणं च कृतम्। रूपाणि फलधातोः लटि लकारे फलति फलतः फलन्ति इत्यादीनि। लिटि प्रथम पुरुषैकवचने तु पफाल इति भवति। द्विवचने बहुवचने च एत्वाभ्यास लोपो भवतः। यद्यपि अयं धातुः ल्योन् निमित्तादेशादिः वर्तते। अतः एक हल मध्ये आदेशादेर लिटि थलि च सेटि इति सूत्राभ्याम् एत्वाभ्यास लोपौ न प्राप्नुतः। तथापि अत्र एत्वाभ्यास लोप विधानार्थं सूत्रान्तरं कृतं। तत् आगतम् अस्ति पूर्वमेव। त्रि फल भजत् त्रपश्च इति सूत्रेण फलधातोः किति लिटि सेटि थलि च एत्वाभ्यास लोपौ भवतः। तेन प्रथम पुरुष द्विवचने रूपं भवति फेलतु, बहुवचने फेलुः, उत्तम पुरुषैक वचने फेलिथ, द्विवचने फेलथुः, बहुवचने फेल। उत्तम पुरुषस्य त्रिषु वचनेषु पफाल पफल फेलिव फेलिम। लुटि फलिता लिटि फलिष्यति लोटि फलतु लङि अफलत् विधिलिङि फलेत् आशीर्लिङि फल्यात् लुङि अतोल्रान्तस्य इति सूत्रेण नित्यं वृद्धौ अकारस्य आकारे अफालीत् इति एकमेव रूपम्। अतो हलादिर्लघोः इति सूत्रेण वृद्धि विकल्पं बाधित्वा बाध्य सामान्य चिन्तया अनेन सूत्रेण वृद्धि विकल्पोऽपि बाध्यते उक्तं पूर्वम्। अतः अफालीत् इति एकं रूपं भवति, एकविधं रूपम्। अफालीत् अफालिष्टाम् अफालिषु इत्यादि। लृङि अफलिष्यात् उक्तम् आचार्येण त्रिफल इति एत्वम् अर्थात् एत्वाभ्यास लोपौ फेलतु फेलतु इति उदाहरण प्रदानम्। अफालीत् लुङि
अग्रे धातवः सन्ति मील श्मील स्मील क्ष्मील निमेषणे। निमेषण शब्दस्य अर्थः कः उच्यते निमेषणं संकोचः प्रायः अक्षि संकोचे अक्षि निमेषणे प्रयुज्यते। निमेषो निमेष अक्षिणः उद्घाटने उन्मेषः निमेषणे संकोचे निमेषः। द्वितीयस्तालव्यादिः प्रथमः धातुः श्मील वर्तते द्वितीयः श्मील वर्तते अस्य आदिः तालव्यः शकारः अस्ति। तृतीयो दन्त्यादिः तृतीयः धातुः स्मील वर्तते अस्य आदिः दन्त्यः सकारो वर्तते। एतेषां रूपाणि वक्तव्यानि। मील धातोः लटि मीलति लिटि मिमीला लुटि मीलिता लृटि मीलिष्यति लोटि मीलतु लङि अमीलात् विधिलिङि मीलेत् आशीर्लिङि मील्यात् लुङि अमीलित् लृङि अमीलिष्यात्। तथैव श्मील धातोः लटि श्मीलति लिटि शिश्मील। अत्र शरपूर्वकः खर नास्ति मकारः खर नास्ति अकारः शकार एव शिष्यते शिश्मील। लुटि श्मीलिता लृटि श्मीलिष्यति लोटि श्मीलतु लङि अश्मीलात् विधिलिङि श्मीलेत् आशीर्लिङि श्मील्यात् लुङि अश्मीलित् लृङि अश्मीलिष्यात्। तथैव स्मील धातोः लटि स्मीलति लिटि सिस्मील लुटि स्मीलिता लृटि स्मीलिष्यति लोटि स्मीलतु लङि अस्मीलत् विधिलिङि स्मीलेत् आशीर्लिङि स्मील्यात् लुङि अस्मीलित् लृङि अस्मीलिष्यात्। क्ष्मील धातुः वर्तते लटि क्ष्मीलति लिटि चिक्ष्मील लुटि क्ष्मीलिता लिटि क्ष्मीलिष्यति लोटि क्ष्मीलतु लङि अक्ष्मीलत् विधिलिङि क्ष्मीलेत् आशीर्लिङि क्ष्मील्यात् लुङि अक्ष्मीलित् लृङि अक्ष्मीलिष्यत्। अग्रे पील धातुः वर्तते पील प्रतिष्ठम्भे प्रतिष्ठम्भो रोधनम् अवरोधः। अस्य धातोः रूपाणि लटि पीलति लिटि पिपील लुटि पीलिता लृटि पीलिष्यति लोटि पीलतु लङि अपीलात् विधिलिङि पीलेत् आशीर्लिङि पील्यात् लुङि अपीलित् लृङि अपीलिष्यात्। ततः अणील वर्णे धातुः वर्तते अयम् अणोपदेशः अणो नः इति सूत्रेण अणकारस्य नकारादेशो भवति। नील धातुः अस्ति तस्य रूपाणि लटि नीलति लिटि निनील लुटि नीलिता लृटि नीलिष्यति लोटि नीलतु लङि अनीलत् विधिलिङि नीलेत् आशीर्लिङि नील्यात् लुङि अनीलित् लृङि अनीलिष्यात्। ततः परं शील धातुः वर्तते समाधौ अर्थे अस्ति अयं धातुः। अस्य धातोः रूपाणि लटि शीलति लिटि शिशील लुटि शीलिता लृटि शीलिष्यति लोटि शीलतु लङि अशीलत् विधिलिङि शीलेत् आशीर्लिङि शील्यात् लुङि अशीलित् लृङि अशीलिष्यात्। ततः परं कील धातुः अस्ति कील बन्धने बन्धने अर्थे लटि कीलति लिटि चिकील लुटि कीलिता लृटि कीलिष्यति लोटि कीलतु लङि अकीलात् विधिलिङि कीलेत् आशीर्लिङि कील्यात् लुङि अकीलित् लृङि अकीलिष्यत्। ततः कूल आवरणे आवरणे अर्थे कुल धातुः अस्ति लटि कूलति लिटि चुकूल लुटि कूलिता लिटि कूलिष्यति लोटि कूलतु लङि अकूलत् विधिलिङि कूलेत् आशीर्लिङि कूल्यात् लुङि अकूलित् लृङि अकूलिष्यात्।
ततः शूल रुजायाम संघोषे च रुजायाम रोगे संघोषे अर्थे च अयम धातुः अस्ति। लटि शूलति लिटि शुशूल लुटि शूलिता लिटि शूलिष्यति लोटि शूलतु लङि अशूलत विधिलिङि शूलेत आशीर्लिङि शूल्यात् लुङि अशूलित लिङि अशूलिष्यात्। ततः तूल निष्कर्षे तूल धातु वर्तते निष्कर्षे अर्थे। निष्कर्ष शब्द से अर्थ कः विवृणोति निष्कर्षो नाम निष्कोषणम। निष्कर्ष शब्द से अर्थ वर्तते निष्कोषणम। पुनः निष्कोषणम किं भवति इति जिज्ञासायाम् उच्यते तच्च अंतर्गतस्य बहिर्निस्सारणम्। अंतर्गतः यः अर्थः गुप्तः गोपितो वा तस्य अर्थस्य बहिः प्रसारणं प्रकटीकरणं भवति निष्कर्षः। तत्र तूल धातुः अस्ति। रूपाणि लटि तूलति लिटि तुतूल लुटि तूलिता लिटि तूलिष्यति लोटि तूलतु लङि अतूलात् विधिलिङि तूलेत् आशीर्लिङि तूल्यात् लुङि अतूलित लिङि अतूलिष्यत्। पूल संघाते संघाति भवने एकत्री भवने समवायी करणे। लटि पूलति लिटि पुपूल लुटि पूलिता लिटि पूलिष्यति लोटि पूलतु लङि अपूलत विधिलिङि पूलेत आशीर्लिङि पूल्यात् लुङि अपूलित लिङि अपूलिष्यात्। अतः मूल प्रतिष्ठायाम प्रतिष्ठायाम अर्थे मूल धातु। लटि मूलति लिटि मुमूल लुटि मूलिता लिटि मूलिष्यति लोटि मूलतु लङि अमूलत विधिलिङि मूलेत आशीर्लिङि मूल्यात् लुङि अमूलित लिङि अमूलिष्यत्। फल निष्पत्तौ पूर्वम यह फल धातुः आगतः सः आदित अपि आसीत् ईत् अपि आसीत्। इयं न ईत् अस्ति न आदित अस्ति। निष्पत्तौ सिद्धौ अर्थे अयं धातुः। रूपाणि तथैव भविष्यन्ति। लटि फलति लिटि पफाल फेलतु फेलुः त्रीणि फल भजत्रपश्च इत्यनेन एत्वाभ्यास लोपेन। लुटि फलिता लिटि फलिष्यति लोटि फलतु लङि अफलत विधिलिङि फलेत आशीर्लिङि फल्यात् लुङि अफालित लिङि अफलिष्यात्। चुल्ल भावकरणे चुल्ल धातुः अस्ति भावकरणे अर्थे। भावकरणं किं भवति उच्यते भावकरणम् अभिप्रायाविष्कारः। यः अभिप्रायः वक्तुः तस्य आविष्करणं प्रकटनं प्रकाशनं भवति। वक्त्रा स्वस्य अभिप्रायस्य प्रकाशनं भवति भावकरणं। तत्र वर्तते चुल्ल धातुः। लटि चुल्लति लिटि चुचुल्ल लुटि चुल्लिता लिटि चुल्लिष्यति लोटि चुल्लतु लङि अचुल्लत विधिलिङि चुल्लेत आशीर्लिङि चुल्यात् लुङि अचुल्लित लिङि अचुल्लिष्यत्। ततः फुल्ल विकसने विकासने विकासे अर्थे अयं धातुः अस्ति। लटि फुल्लति लिटि पुफुल्ल लुटि फुल्लिता लिटि फुल्लिष्यति लोटि फुल्लतु लङि अफुल्लत विधिलिङि फुल्लेत आशीर्लिङि फुल्यात् लुङि अफुल्लित लिङि अफुल्लिष्यात्। ततः चिल्ल शैथिल्ये भावकरणे च चिल्ल धातुः शैथिल्ये शिथिली भावे भावकरणे च भावकरणस्य अर्थः पूर्वम् उक्तः अभिप्रायाविष्कारः। अस्य रूपाणि लटि चिल्लति लिटि चिचिल्ल लुटि चिल्लिता लिटि चिल्लिष्यति लोटि चिल्लतु लङि अचिल्लत
विधिलिंगी चिल्लेत आशीर्लिंगी चिल्ल्यात लुंगी अचिल्लित लृंगी अचिल्लिष्यात् ततः तिलगतौ गत्यर्थकः तिल धातुः अस्ति लटि तेलति लघुपदः अस्ति उपधा गुणे इकारस्य एकारे लटि रूपं भवति तेलति लिटि तितेल तितिलतु तितिलुः लुटि तेलिता लिटि तेलिष्यति लोटि तेलतु लंगी अतेलात् विधिलिंगी तेलेत आशीर्लिंगी तिल्यात् लुंगी अतेलीत लिंगी अतेलिष्यत् तिल्ल इत्येके केषाञ्चित् मते तिल्ल इति धातुः अस्ति तन्मतानुसारेण लटि तिल्लति लिटि तितिल्ल लुटि तिल्लिता लिटि तिल्लिष्यति लोटि तिल्लतु लंगी अतिल्लत् विधिलिंगी तिल्लेत आशीर्लिंगी तिल्यात् लुंगी अतिल्लित लिंगी अतिल्लिष्यात् ततः धातवः सन्ति वेल्द्रि चेल्द्रि केल्द्रि खेल्द्रि श्वेल्द्रि वेल्ल चलने चलने अर्थे एते धातवः सन्ति तत्र पंच ऋडिदितः आदितः वेल्द्रि इत्यारभ्य श्वेल्द्रि पर्यन्तं पंच धातवः सन्ति ते ऋडिदितः सन्ति षष्ठो लोपदः षष्ठः धातुः वेल्ल इति अयं ऋदुपदः नास्ति अपितु अस्य उपधायाम् अपि लकारः अस्ति लकारान्तोऽपि अस्ति लकारोपधः अपि अस्ति लकारद्वय संयोगः अस्ति रूपाणि वेल धातोः लटि वेलति लिटि विवेल विवेलतुः विवेलुः लुटि वेलिता लिटि वेलिष्यति लोटि वेलतु लंगी अवेलात् विधिलिंगी वेलेत आशीर्लिंगी वेल्यात् लुंगी अवेलीत लिंगी अवेलिष्यात् चेल धातोः लटि चेलति लिटि चिचेला लुटि चेलिता लिटि चेलिष्यति लोटि चेलतु लंगी अचेलात् विधिलिंगी चेलेत आशीर्लिंगी चेल्यात् लुंगी अचेलीत लिंगी अचेलिष्यात् अग्रे केल धातुः वर्तते लटि केलति लिटि चिकेल चिकेलतुः चिकेलुः लुटि केलिता लिटि केलिष्यति लोटि केलतु लंगी अकेलात् विधिलिंगी केलेत आशीर्लिंगी केल्यात् लुंगी अकेलीत लिंगी अकेलिष्यात् अतः खेल धातुः अस्ति लटि खेलति लिटि चिखेल लुटि खेलिता लिटि खेलिष्यति लोटि खेलतु लंगी अखेलत विधिलिंगी खेलेत आशीर्लिंगी खेल्यात् लुंगी अखेलीत लिंगी अखेलिष्यात् अंतिमः षष्ठः नहीं पंचमः धातुः क्ष्वेल वर्तते क्ष्वेल धातोः रूपाणि लटि क्ष्वेलति लिटि चिक्ष्वेल लुटि क्ष्वेलिता लिटि क्ष्वेलिष्यति लोटि क्ष्वेलतु लंगी अक्ष्वेलात् विधिलिंगी क्ष्वेलेत आशीर्लिंगी क्ष्वेल्यात् लुंगी अक्ष्वेलीत लिंगी अक्ष्वेलिष्यात् वेल्ल धातोः रूपाणि लटि वेल्लति लिटि विवेल्ल लुटि वेल्लिता लिटि वेल्लिष्यति लोटि वेल्लतु लंगी अवेल्लत् विधिलिंगी वेल्लेत आशीर्लिंगी वेल्यात् लुंगी अवेल्लित लिंगी अवेल्लिष्यात् अतः परम पेल्द्रि फेल्द्रि शेल्द्रि गतौ त्रयः धातवः गत्यर्थकाः सन्ति सर्वेपि ऋदितः सन्ति पेल धातोः रूपाणि लटि पेलति लिटि पिपेल लुटि पेलिता लिटि पेलिष्यति लोटि पेलतु लंगी अपेलत विधिलिंगी पेलेत आशीर्लिंगी पेल्यात् लुंगी अपेलीत लिंगी अपेलिष्यत फेल धातोः लटि फेलति लिटि पिफेल
पिफेलतु पिफेलुः, लुटि फेलिता लिटि फेलिष्यति, लोटि फेलतु लङि अफेलत, विधिलिंगी फेलेत, आशीर्लिंगी फेल्यात, लुङि अफेलित, लिंगी अफेलिष्यात्। ततः शेल धातुः अस्ति। लटि शेलति लिटि शिशेला, लुटि शेलिता लिटि शेलिष्यति, लोटि शेलतु लङि अशेलात्, विधिलिंगी शेलेत, आशीर्लिंगी शेल्यात्, लुङि अशेलित, लिंगी अशेलिष्यत्। ततः शेल्द्रि इत्येके केषाञ्चित् मते शोपदेशः शेल धातुः वर्तते। धात्वादेशः सः इति मूर्धन्यस्य स्थाने दन्त्यादेशे शेल धातुः भवति। तस्य रूपाणि लटि शेलति लिटि शिशेल। उत्तरखण्डस्य सकारस्य आदेश प्रत्यययो इति षत्वेन। लुटि शेलिता लिटि शेलिष्यति, लोटि शेलतु लङि अशेलात्, विधिलिंगी शेलेत, आशीर्लिंगी शेल्यात्, लुङि अशेलित, लिंगी अशेलिष्यात्। ततः स्खल संचलने, संचलने अर्थे स्खल धातुः वर्तते। लटि स्खलति, लिटि चस्खाल चस्खलतु चस्खलु, लुटि स्खलिता लिटि स्खलिष्यति, लोटि स्खलतु लङि अस्खलत्, विधिलिंगी स्खलेत, आशीर्लिंगी स्खल्यात्, लुङि अतोल्रान्तस्य इति वृद्ध्या अस्खालीत, लिंगी अस्खलिष्यात्। गच्छतः स्खलनं क्वापि भवत्येव प्रमादतः। हसन्ति दुर्जनास्तत्र समादधति सज्जनाः। यः चलति स एव स्खलति, यः शेते स न स्खलति। आधुनिक काले तो पर्यंक शयनात् स भी स्खलति। पर्यंकात् अतः पतति, पतनं भवति तस्य। अतः भूमौ शय्यावरम्, तत्र स्खलन भयं नास्ति। भवतु स्खल धातोः रूपाणि उक्तानि। अग्रे वर्तते खल संचये। संचये अर्थे खल धातुः अस्ति। लटि खलति, लिटि चखाल चखलतु चखलु। रणनिमित्तादेशादित्वात् एत्वाभ्यास लोपौ न भवतः। लुटि खलिता लिटि खलिष्यति, लोटि खलतु लङि अखलत्, विधिलिंगी खलेत, आशीर्लिंगी खल्यात्, लुङि अखालीत, लिंगी अखलिष्यात्। खलः शब्दः अस्मादेव धातोरागतः। यः संचिनोति स खलः। किम् अयमेव अर्थः खलतीति खलः। गल अदने, पंजाबी भाषायां की गल अत्र वार्तायाम् अर्थे भवति, अत्र तु अदने अर्थे भक्षणे अर्थे वर्तते। लटि गलति, लिटि जगाल जगलतु जगलुः, लुटि गलिता लिटि गलिष्यति, लोटि गलतु लङि अगलत्, विधिलिंगी गलेत, आशीर्लिंगी गल्यात्, लुङि अगालीत, लिंगी अगलिष्यत्। हिंदी भाषायां दाल गलना दाल न गलना भवति। शल गतौ शोपदेशः धात्वादेशः इति मूर्धन्यस्य स्थाने दन्त्यादेशे सल धातुः अस्ति। अस्य रूपाणि लटि सलति, लिटि ससाल सेलतु सेलुः, लुटि सलिता लिटि शलिष्यति, लोटि सलतु लङि असलत, विधिलिंगी सलेत, आशीर्लिंगी सल्यात्, लुङि असालीत, लिंगी असलिष्यात्। दल विशरणे, विशरणम् अवयवानां शिथिलीभाव पूर्वमपि उक्तम्। लटि
दलति लिटि ददाल देलतु देलुः लुटि दलिता लिटि दलिष्यति लोटि दलतु लङि अदलत विधिलिंगी दलेत आशीर्लिंगी दल्यात लुङि अदालित लृङि अदलिष्यात् लिटि ददाल इति प्रयोगः न हाँ लिटि ददाल इति ददाल देलतु देलु लिटि लकारे दल धातु रूपाणि जातानि अग्रे श्वल श्वल्ल आशु गमने शीघ्र गमने अर्थे एतौ द्वौ धातु वर्तेते श्वल धातु रूपाणि लटि श्वलति लिटि शश्वाल शश्वलतु शश्वलुः लुटि श्वलिता लिटि श्वलिष्यति लोटि श्वलतु लङि अश्वलत् विधिलिंगी श्वलेत आशीर्लिंगी श्वल्यात् लुङि अश्वालीत लृङि अश्वलिष्यात् श्वल्ल धातु रूपाणि लटि श्वल्लति लिटि शश्वल्ल लुटि श्वल्लिता लिटि श्वलिष्यति लोटि श्वल्लतु लङि अश्वल्लत् विधिलिंगी श्वल्लेत आशीर्लिंगी श्वल्यात् लुङि अश्वल्लीत अत्र अतोल्रान्तस्य इति न प्रवर्तते कुतः यतो हि अकार समीपवर्ती यः लकारः तदन्तम् अङ्गं नास्ति यल्लकारान्तम् अङ्गम् अस्ति स लकारः अकार समीपवर्ती नास्ति मध्ये लकारान्तरेण व्यवधानात् अतः अश्वल्लीत इति रूपं भवति लृङि अश्वल्लिष्यात् एवं च श्वल्ल धातु पर्यन्तं धातूनां रूपाणि उक्तानि अत्रैव भवतु पाठविरामः अग्रे पाठः अग्रिमे दिने ओम शान्तिः शान्तिः शान्तिः।